हरिः ओम् नमस्कारः। आरो सूर्य श्रोतॄणां कृते स्वागतम्। वयं श्रीमदरविन्दस्य जीवनचरितं पठन्तः शृण्वन्तः परिशीलयन्तः स्मः। तस्य बाल्यं, विदेशे पठनं, स्वदेशागमनं, स्वदेशे तत्र स्थितिः कथमस्ति, भारतीयानाम् अस्माकम् उपरि आधिपत्यं कथमस्ति इत्यादिकं सर्वमपि ज्ञात्वा तस्य विरोधः, तत्र कथं विरोधं कुर्मः इति मन्दं यदा तत्र यदा सर्वे न जानीयुः तदा तस्य स्वतन्त्रसमरस्य प्रचारनिमित्तं यदि वक्तव्यं सोल्जर्स् सैनिकानां निर्माणम् इत्यादिकं सर्वं कृतवान् इति। एतत् सर्वं दृष्ट्वा, एतत् सर्वं ज्ञात्वा वस्तुतः किमपि प्रचलदस्ति अस्माकं विरोधम् इति ज्ञातवन्तः तत्र अस्माकं भारतदेशं पालयन्तः आङ्ग्लेयाः, परन्तु कुतः कः इति तु न ज्ञातवन्तः एव। परन्तु कस्यचित् विदेशीयस्य तत्र भुसुण्डप्रयोगेन, तत्र पिस्टोल् प्रयोगेन मरणम् अभवत् इति। तत्र ये कृतवन्तः ते एतस्य अरविन्दस्य गणे एव कोऽपि अस्ति इति इत्यादिकं परिशील्य ज्ञात्वा कथमपि एतं गृहीत्वा एतं निरोधं कृतवन्तः, कारागारे बद्धवन्तः। कथम् अत्यधिकं किम् आसीत् इत्युक्ते भारतीयानाम् उपरि एतस्य लेखनानां प्रभावः। तत्र तस्य कथं किम् उक्तवान् इत्युक्ते अस्माकं देशः तत् कथमस्ति, के परिपालयन्तः सन्ति, अस्माकं जीवनं कथमस्ति इति परिशीलयन्तु इत्यादिकं। तदा कमपि दोषारोपणं कृत्वा तं कारागारे बद्धवन्तः इति। तत्र यत् भवितव्यं तत् इत्युक्ते तस्मिन् यत् भवितव्यं तत् अरविन्दस्य जीवने अभवत् इति। इत्युक्ते तत्र वासुदेवस्य दर्शनम् अभवत्। सर्वत्र वासुदेवः, वसुदेवमयम् एतत् भूमिः इति महोदयः ज्ञातवान् इति। तत्र तस्य साक्षात् अनुभवाः। यदा तत्र गीतां पठितवान्, पठनेन तस्य सन्देहाः आगताः, सन्देहानां निवारणमपि सञ्जातं। विवेकानन्दः एव आगत्य, इत्युक्ते तस्मात् किञ्चित् पूर्वमेव शरीरत्यागं कृतवान् विवेकानन्दः। अतः तस्य आगमनम् अभवत्। तेन सह अरविन्दस्य तत्र वार्तालापः कदाचित् वाग्विवादरूपेण अपि अभवत् इत्यादिकं। विवेकानन्दः अपि अरविन्दस्य विचारं, मतिम्, आलोचनां ज्ञात्वा तम् अभिनन्दितवान् इति। अस्तु तदा एव अग्रे सरतु इति आशिषा अनुगृहीतवान् इति वयं सर्वं ज्ञातवन्तः। अत्र विशेषरूपेण ज्ञातव्यं किम् इत्युक्ते तस्य कारागारात् बहिः आगमनाय अपि विशेषप्रयत्नः करणीयः अभवत्। तदर्थं तत्र अरविन्दस्य भगिनी पत्रकाराणां प्रोत्साहेन जनान् पृष्टवती, धनमागतं। तत्र प्रसिद्धः न्यायवादी नर्तनः नारद इति, सः प्रभुत्वपरतया, सर्वकारपरतया वादं कृतवान् इति। चित्तरञ्जन दास् इति कश्चन प्रमुखः न्यायवादी अरविन्दस्य पक्षं स्वीकृतवान् इत्यादिकं सर्वं वयं ज्ञातवन्तः। कथमपि न्यायनिर्णयं तु एतस्य अनुकूलमागतम्, इत्युक्ते देशस्य अनुकूलमागतम् इति। तत्र निर्णयः अनुकूलतया आगतः इति अस्माभिः ज्ञातव्यं। बहिरागमनानन्तरम् उत्तरपरा तत्र तस्य भाषणमपि वयं दृष्टवन्तः।
ज्ञातवन्तः। किमित्युक्ते सर्वत्र अहम् इदानीं यत् कुर्वन्नस्मि तत् अहं न, सः एव मत्तः कारयन्नस्ति। अहम् अत्र यत् वक्तुमिच्छामि, किं वक्तुमिच्छामि, किं वक्तव्यम् इति अपि मम न ज्ञायते। वस्तुतः अहं किमपि चिन्तितवान्, किन्तु इदानीं मम मुखात् किम् आगच्छति इति अहं न जानामि, किन्तु एतत् तु वासुदेवः एव वाचयन् अस्ति इति अपि अरविन्दः उत्तरपारा भाषणे उक्तवान् इति तादृशं सङ्ग्रहरूपेण वयं दृष्टवन्तः। तस्य अग्रे किं कथम् इत्युक्ते ततः चन्दोडि एतत् सर्वमपि सिस्टर् निवेदिता इति विवेकानन्दस्य शिष्या सा सूचितवती इति। पुनः भवन्तं बद्धुं पुनः कारागारे कथमपि भवान् स्थापनीयः, नो चेत् बहु डेञ्जरस् प्रमादकरः भवान् अस्ति इति, विपत्करः भवान् तस्य राज्यस्य भवेत् इति ते चिन्तयन्तः सन्ति इति कथनेन किमपि तत्र कृत्वा तं चन्द्रनगरम् इति तत्र प्रेषितवन्तः। ततः तस्य अन्तः प्रेरणा आसीत् पाण्डिचेरीं गतवान् इति वयं दृष्टवन्तः। 1910 वर्षे 1910 पाण्डिचेरीं गत। तदा स्वातन्त्र्यसमरे अरविन्देन सह ये आसन् तस्य मित्राणि वा तस्य अभिमानिनः वा, ते केचन तं त्यक्त्वा स्थातुं ये न शक्ताः ते अपि पाण्डिचेरीं गतवन्तः, तत्र एव स्थितवन्तः इति। इतः अन्यत् पार्श्वे अस्माभिः अन्यदपि द्रष्टव्यमस्ति। 1878 वर्षे 1878 प्यारिस् इति राज्ये तस्मिन् तत्र एकस्याः शिशोः जन्म जाता। फेब्रवरी मासे 21 दिनाङ्के 21 फेब्रवरी 1878 तस्याः नाम मिर्रा अल्फासा इति। तस्याः किञ्चित् यदा वर्षत्रय प्राय आसीत् ततः प्रभृति तस्याः सा एकाकिनी तथा आसने उपविशति स्म। तस्याः माता अपि तं बहु तर्जयति स्म, किमर्थं तथा एकाकिनी उपविशति, गच्छतु क्रीडतु इत्यादिकं। किन्तु सर्वैः बालैः सह क्रीडने वा सामान्यबालिका एव तस्याः व्यवहारः न भवति स्म। किमर्थं तस्याः अन्तः किमपि प्रचलत् भवति, तत्र किमर्थं किमपि मया किमपि करणीयमस्ति इति। सा बहु तत्र कलाकारिणी, विदुषीमणि, सर्वमपि सा तत्र श्रेष्ठा आसीत्। तस्याः कोऽपि भगवद्गीता अनुवादं तत्र अन्यभाषायाम् तत्र अनूदित ग्रन्थं केऽपि दत्तवन्तः, तत् सा पठितवती, परन्तु तत् इत्यपि उत्तम अनुवादः न आसीत् इति। तत् पठित्वा सा इति ज्ञातवती तत्र कृष्णः पठनसमये एकैकस्य विषयस्य अवगमनं यदा भवति स्म तस्याः अन्तः एव कश्चन रूपः तस्य दृश्यते स्म। तस्य रूपस्य सा एकं नाम कृतवती कृष्णा इति। असु कालान्तरे तस्याः विवाहः अभवत्। पतिना सह सा तत्र पत्युः कार्यनिमित्तं यद्यपि आगच्छन् अस्ति, तेन सह सा पुदुच्चेरी इति तत्र आगतवती। तत् कदा अभवत् इत्युक्ते 1914 दिनाङ्के, प्रायः मार्च् मासे 29 दिने। एतावत् किमर्थं वदामः इत्युक्ते तत्र किञ्चित् विशिष्टमपि अभवत् इति। तत्र आगमनानन्तरं तत्र अरविन्दः इति कश्चन योगी तत्र अस्ति इति ज्ञातवती। सा तत् कुत्र अस्ति इति ज्ञात्वा तत्र सा गन्तुं सिद्धा आसीत्। सा अत्र अरविन्दः तस्य
अन्य अनुयायिभिः सह एकत्र उपरि अट्टे उपविश्य सर्वे आसन्दानि स्थापितवन्तः आसनानि ते वार्तालापं कुर्वन्तः आसन् तदा अरविन्दः उक्तवान् इति अन्यदेकम् आसनं स्थापयन्तु इति ते किमर्थम् इति पृष्टवन्तः न स्थापयन्तु काचित् आगच्छति इति उक्तवान् भवतु एषः किमपि वदति इति अस्तु ते स्थापितवन्तः तदा तत्र हठात् एषा तत्र अरविन्दं द्रष्टुम् आगतवती मिर्रा अल्फासा माता सा आगतवती तं दृष्टवती पार्श्वमुखं तं पार्श्वे अन्यत्र पश्यन्तं श्रीमद् अरविन्दं दृष्ट्वा तस्याः मनसि झटिति विचारः आगतः अरे एतमेव किल अहं नित्यं कृष्णा इति नाम कृत्वा पश्यन्ती आसम् इति तस्याः मनसि आगतः किमपि नास्ति आसने अरविन्दः उपविष्टवान् एषा गत्वा तस्य पादस्य समीपे एवं तत्र जानु उपरि उपविश्य तस्य सा तस्मै नमः इति प्रणामं कृतवती तत्रैव सर्वे पार्श्वे ये उपविष्टवन्तः ते सर्वेपि झटिति तस्मिन् क्षणे एव उत्थितवन्तः तेषाम् आसनान् त्यक्त्वा यतः किमर्थम् एषः तावत्पर्यन्तम् अरविन्देन सह एवमेव अटन्ति स्म सः कोऽपि प्रमुखः इत्यादिकं किमपि तेषां विचारः न आसीत् यदा सा तदा उपविष्टवती तात् दृश्यं दृष्ट्वा सर्वे चकिताः अभवन् अस्तु तत् किं ततः किम् अभवत् इत्यादिकं वयम् अग्रे जानीमः किन्तु एवं श्रीमातुः पाण्डिचेरी आगमनमस्ति तत्र अब्सल्यूट् सरेण्डर् इति वदन्ति सम्पूर्ण शरणागतिः तत्र तत् दृष्टवान् अरविन्दः तस्याम् इति एतत् पर्यन्तं वयम् अद्य स्थगयामि अग्रे श्रीमाता आगतवती इति ततः परं किमभवत् अरविन्दस्य जीवने भूमौ भारतदेशे विश्वे अपि किं किम् अभवत् इति स्वल्परूपेण ज्ञातुं प्रयत्नं कुर्मः जयतु जयतु भारतम् जयतु जयतु संस्कृतम् स्वस्ति।